ॐ सरस्वत्यै नमः ॐ महाभद्रायै नमः ॐ महामायायै नमः ॐ वरप्रदायै नमः ॐ श्रीप्रदायै नमः ॐ पद्मनिलयायै नमः ॐ पद्माक्ष्यै नमः ॐ पद्मवक्त्राय नमः ॐ शिवानुजायै नमः ॐ पुस्तकभृते नमः ॐ ज्ञानसमुद्रायै नमः ॐ रमायै नमः ॐ परायै नमः ॐ कामरूपायै नमः ॐ महाविद्यायै नमः ॐ महापातकनाशिं नमः ॐ महाश्रयायै नमः ॐ मालिन्यै नमः ॐ महाभोगायै नमः ॐ महाभुजायै नमः ॐ महाभागायै नमः ॐ महोत्साहायै नमः ॐ दिव्याङ्गायै नमः ॐ सुरवन्दितायै नमः ॐ महाकाल्यै नमः ॐ महापाशायै नमः ॐ महाकारायै नमः ॐ महाङ्कुशायै नमः ॐ पीतायै नमः ॐ विमलायै नमः ॐ विश्वायै नमः ॐ विद्युन्मालायै नमः ॐ वैष्णव्यै नमः ॐ चन्द्रिकायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रलेखाविभूषितायै नमः ॐ सावित्र्यै नमः ॐ सुरसायै नमः ॐ देव्यै नमः ॐ दिव्यालङ्कारभूषितायै नमः ॐ वाग्देव्यै नमः ॐ वसुधाय नमः ॐ तीव्रायै नमः ॐ महाभद्रायै नमः ॐ महाबलायै नमः ॐ भोगदायै नमः ॐ भारत्यै नमः ॐ भामायै नमः ॐ गोविन्दायै नमः ॐ गोमत्यै नमः ॐ शिवायै नमः ॐ जटिलायै नमः ॐ विन्ध्यवासाय नमः ॐ विन्ध्याचलविराजिताय नमः ॐ चण्डिकायै नमः ॐ वैष्णव्यै नमः ॐ ब्राह्म्यै नमः ॐ ब्रह्मज्ञानैकसाधनायै नमः ॐ सौदामिन्यै नमः ॐ सुधामूर्त्यै नमः ॐ सुभद्रायै नमः ॐ सुरपूजितायै नमः ॐ सुवासिं नमः ॐ सुनासायै नमः ॐ विनिद्रायै नमः ॐ पद्मलोचनायै नमः ॐ विद्यारूपायै नमः ॐ विशालाक्ष्यै नमः ॐ ब्रह्मजायायै नमः ॐ महाफलायै नमः ॐ त्रयीमूर्त्यै नमः ॐ त्रिकालज्ञायै नमः ॐ त्रिगुणायै नमः ॐ शास्त्ररूपिण्यै नमः ॐ शसुरप्रमधिन्यै नमः ॐ शुभदायै नमः ॐ सर्वात्मिकाय नमः ॐ रक्तबीजनिहन्त्र्यै नमः ॐ चामुण्डायै नमः ॐ अम्बिकायै नमः ॐ मुण्डकाय प्रहरणायै नमः ॐ धूम्रलोचनमर्दनायै नमः ॐ सर्वदेवतास्तुतायै नमः ॐ सौम्यायै नमः ॐ सुरासुरनमस्कृतायै नमः ॐ कालरात्र्यै नमः ॐ कलाधारायै नमः ॐ ॐसौभाग्यदायिन्यै नमः ॐ वाग्देव्यै नमः ॐ वरारोहायै नमः ॐ वाराह्यै नमः ॐ वारिजासनायै नमः ॐ चित्राम्बराय नमः ॐ चित्रगन्धायै नमः ॐ चित्रमाल्यविभूषितायै नमः ॐ कान्तायै नमः ॐ कामप्रदायै नमः ॐ वन्द्यायै नमः ॐ विद्याधरसुपूजितायै नमः ॐ श्वेतासनायै नमः ॐ नीलभुजायै नमः ॐ चतुर्वर्गफलप्रदायै नमः ॐ चतुराननसाम्राज्यायै नमः ॐ रक्तमध्याय नमः ॐ निरञ्जनायै नमः ॐ हंसासनायै नमः ॐ नीलजङ्घायै नमः ॐ ब्रह्मविष्णुशिवात्मिकाय नमः